परमात्मने नमः श्रीमद्भगवद्गीता अथ दशमोऽध्यायः विभूतियोगः श्रीभगवान् ीनां च सर्वश व्योमजमनादिं च वेति लोकमहेश्वरम् असंदस्समध्येषु सर्वपापै प्रमुच्यते तुष्टिः तपोदानं यशो यश भवन्ति भावा वता शिवकल्पे योगेन मत्जितेनाद्रसंशयः अहं सर्वस्य मत् प्रपातसे इति मत्वा भजन्ते मां बुधा भाव णान् बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति चरमन्ति तेषां च गृष्टा वदतां ददामि बुद्धियोगन्तं तेन भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष् अर्जुनसंवादे विभूतियोगो नाम दशमोऽध्याय हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं श्रीकृष्ण